वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेभ्यः सर्वाभ्यश्च स्वागतं सुस्वागतं च व्याहरामि। अहं किशोरचंद्र पाठी। इदं प्रथमं पत्रं भवति। ग्रन्थस्य नाम भवति लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखर ग्रन्थस्य संज्ञा प्रकरणम् आश्रित्य विचारः प्रचलति। अद्य तु उपदेश शब्दार्थ विषये व्याख्यानं करिष्यते। अस्य पाठस्य मुख्यांशाः एवं भवन्ति। दीक्षितमते उपदेश शब्दार्थः भावघयन्तपक्षे दोष प्रदर्शनम् उद्देश्य उपदेशयोः साङ्कर्यं करणघयन्तपक्षे भाष्यकारस्य नागेशस्य च सम्मतिः करणल्युडन्तपक्षे वार्तिककारस्य अभिमतं सूत्रे उपदेशपदस्य अनुवृत्त्यभावः। अधुना उपक्रमः इत्संज्ञाविधानाय हलन्त्यमिति सूत्रं पाणिनिना प्रणीतम्। उपदेशे अन्त्यम् स्यात् इति सूत्रार्थः। अस्य सूत्रस्य अर्थः प्रतिपादितः पूर्वपाठे, अतः अधिकं न वच्मि। अत्र सूत्रे उपदेशपदम् अनुवर्तते। तस्य अनुवर्तमानस्य उपदेशशब्दस्य को अर्थः? अस्य शब्दस्य प्रतिपादनावसरे विदुषाम् अपि मतभेदो दरीदृश्यते। बहुषु अर्थेषु उपदेशशब्दस्य प्रयोगो दृश्यते। तद्यथा प्रदर्शनम्, अधिन्यस्तकरणं, कथनं, ज्ञापकं, दानं, स्वीकृतिः, अर्पणम्, उच्छर्गः, करप्रदानं, निर्देशः, आदेशः, अध्यापनम्, उपदेशदानम्, उल्लेखः, घोषणा, उक्तिः, नामग्रहणम्, आह्वानम्, उद्दिष्टकरणम्, निर्णयदानम् एवं आदिषु अर्थेषु दिशधातुः उपपूर्वक दिशधातुश्च लभ्यते। अत्र भावघयन्तः, करणघयन्तः, करणल्युडन्तः उपदेशशब्दः इति शास्त्रकारैः स्वकीयं मतं प्रदर्शितम्। आदौ सूत्रार्थः प्रतिपादितः। अधुना दीक्षितमते उपदेशशब्दार्थः विविच्यते। उपपूर्वकात् दिशधातोः भावे च इति सूत्रेण भावे अर्थे घञ् प्रत्यये उपदेशशब्दो निष्पन्नः। उपदेशनम् उपदेशः इति अर्थः। उपशब्दः आद्यर्थकः, दिशधातु उच्चारणार्थकः, उपदेशशब्दस्य आद्योच्चारणम् अर्थः। आद्यमना आद्यम् उच्चारणम् इति। अत्र यस्य कस्यापि आद्योच्चारणं न गृह्यते, किन्तु पाणिनीय प्रवर्तक आचार्याणां पाणिनि, कात्यायन, पतंजलिनां प्रथमोच्चारणं गृह्यते। उच्चारणे आद्यत्वञ्च अज्ञात स्वस्वरूप ज्ञापकत्वम् इति नागेशेन उक्तम्। अर्थात् अज्ञातस्य स्वस्य स्वरूपस्य
ज्ञापकत्वं नाम बोधकत्वं। यथा शन इति उदाहरणं। गुप्तिज किद्भ्यः सन इति। अधुना कयटमते उपदेश शब्दार्थः विविच्यते। एकाच उपदेश इति सूत्रे उच्चारणार्थकः उपदेश शब्दः स्वीकृतः कयटेन। तत्रैव सूत्रे इत्संज्ञाविधौ उच्चारणवचनः उपदेशीयर्गृह्यते इति कयटेन उक्तम्। इत्संज्ञाविधौ उच्चारणार्थकः दिस् धातुः स्वीक्रियते इति तस्य आशयः। अत्र आद्यत्वरूप अर्थः न लब्धः। परन्तु आदे च उपदेश इति सूत्रे प्रदीपे येषां स्वरूप ज्ञापनाय अपूर्वम् उच्चारणं तेषामेव उपदेश व्यवहारः इति कयटेन प्रतिपादितम्। अत्र तु उपदेश शब्दस्य आद्योच्चारण रूप अर्थः प्रदर्शितः। उच्चारणं बोधानुकूल शब्द प्रयोगः। ज्ञानं किंचित विषयम् अवलंब्य एव भवति। यथा च बोधानंतर निरूपित विषयता निरूपक बोधानुकूलः शब्द प्रयोगः आद्य उच्चारणम्। उपदेश शब्दस्य आद्य उच्चारणार्थे भाष्य प्रमाणम् अधुना उपस्थाप्यते। आदे च उपदेश अशीति सूत्रे भाष्ये उद्देशश्च प्रातिपदिकानां नोपदेशः इति उक्तम्। अत्र उद्देश्य उपदेशयोः भिन्नत्वं सूचितं। गुणैः प्रापणम् उद्देशः। गुणैः नाम साधारण धर्मैः प्रापणं प्रतिपादनम् उद्देशः अर्थात साधारण प्रसिद्ध धर्मैः कथनम् उद्देशः। अनेन भाष्येण अपूर्व उच्चारणम् उपदेश इत्यर्थः संगच्छते। उपदेशे अजनुनासिक इति सूत्रे भाष्येपि प्रत्यक्षम् आख्यानम् उपदेशः इति उक्तम्। अर्थात साक्षात् कथनम् उपदेशः। यथा कश्चित् कर्णं गृहीत्वा अयं ते गहुः इति प्रतिपादयति, एवं गुप्तिज किद्भ्यः सन इत्यत्र सन प्रत्यय उच्चारणे सन्त्व प्रकारकं प्रत्यक्षं श्रोतेन्द्रियेण जायते। अतः सन प्रत्यय उपदेश व्यवहारः संगच्छते। अनेन भाष्येणापि अज्ञात स्वस्वरूप ज्ञापकत्वरव अर्थः विवक्षितः। अधुना भावघयन्त पक्षे दोषः प्रदर्श्यते। यदि भावघयन्तम् आद्योच्चारणार्थकम् उपदेशपदं हलन्त्यम् इति उत्तरसूत्रेऽपि अनुवर्तते, तदा बहवो दोषाः आपतन्ति। तत्र प्रथमः दोषः भवति तौषत् इति सूत्रेण शत्रुसानचोः सत्संज्ञा विधीयते। एवं च लुटः सदवा इति सूत्रेण शत्रुसानचौ प्रत्ययो विहितौ स्तः। अत्र शत्रुसानचादिरूपेण उच्चारणाभावात् उपदेशत्वं नास्ति। उपदेशत्वभावात् शत्रुप्रत्ययस्य सकाररूकारयोः सानच् प्रत्ययस्य सकारचकारयोः इत्संज्ञा न स्यात् इति प्रथमः दोषः। द्वितीयः दोषः भवति कवतु निष्ठा इति सूत्रेण निष्ठासंज्ञा विहिता। एवं च निष्ठा इति सूत्रेण धातोः कवत्वोः प्रत्ययोः विधानं भवति। धातोः क प्रत्ययस्य विधानं भवति, कवतु प्रत्ययस्यापि विधानं भवति। परन्तु
अत्र सूत्रे त्कत् कवत्वोः साक्षात् उच्चारणाभावात् उपदेशत्वं नास्ति। तेन तयोः अवयवानाम् इत्वं न प्राप्नोति। एवं च तृतीयः दोषः भवति राजपूर्वकात् सुधातोः राजसूय सूर्य मृषोद्य इति सूत्रेण क्य प्रत्यये निपातनात् राजसूय शब्दः निष्पन्नः। अत्र क्य प्रत्ययस्य प्रत्यक् कथनत्वाभावात् उपदेशस्य अभावः अस्ति। तथा च क्य प्रत्ययस्य पकारस्य इत्संज्ञा न स्यात्। एवं च चित्य इत्यत्र अनुमीतक्यवादीनां पकारस्य इत्संज्ञापि न प्राप्नोति। राजसूय शब्दे क्यपः उच्चारणार्थत्वम् अस्ति इति शंका उत्थाप्यते। राजसूय शब्द साधकस्य अनुमीयमानवचनस्य प्रत्ययस्य अनुच्चारणेपि बदः सुपि क्यप्च इति सूत्रे क्यप् प्रत्ययः उच्चारितः। अतः तत्र उपदेशात् इत्वं सिद्धम् इति शंका आगच्छति। अस्याः शंकायाः समाधानम् इत्थं भवति यत् वस्तुतः बदः सुपि क्यप्च इति सूत्रे उच्चारितः क्यप् प्रत्ययः न एतत् संबंधी। अर्थात राजपूर्वक सुधातुतरत्व विशिष्टस्य क्यप् प्रत्ययस्य बोधको न भवति, किंतु बदधातुतरत्व विशिष्टस्य क्यप् प्रत्ययस्य एव बोधकः। अतः राजसूय इत्यत्र क्यपः उच्चारणाभावात् उपदेशत्वं नास्ति। राजसूय शब्दे क्यपः उच्चारणार्थत्वम् अस्ति इति शंका उत्थाप्यते। एकसंबंधिनः अन्यसंबंधित्व अनभ्युपगमो भाष्येऽपि प्रतिपादितः। तस्यापत्यम् अतय्य इति एकमेव सूत्रमस्तु इति भाष्यकारैः आशंकितम्। तस्यापत्यम् इति एकं सूत्रम्, अतय्य इति अपरं सूत्रम् अस्ति, किन्तु अत्र तस्यापत्यम् अतय्य इति एकमेव सूत्रम् अस्तु। एवं च उपगु शब्दात् तस्य इदम् इति सूत्रेण अपत्यार्थे अण् प्रत्यये औपगमः इति रूपं सिद्धं भवति। अतः तस्यापत्यम् अतय्य इति पृथक् सूत्रं किमर्थमिति जिज्ञासायाम् अन्य शब्द संबद्ध अपत्यार्थस्य अनुक्त रूपशेषत्वमुक्तं भाष्ये। अनेन भाष्येण एकसंबंधिनः अन्यसंबंधिता न भवति इति सूच्यते। उपदेशे अचिति सूत्रे उपदेश शब्दस्य आद्य उच्चारणार्थ स्वीकारे दोषाः न सन्ति। अधुना उद्देश्य उपदेशयोः साङ्कर्यं विवेच्यते। उपदेशे अचिति सूत्रेण उद्देश्यस्यापि ग्रहणं वक्तव्यम् इति भाष्ये आशंकितम्। अर्थात गुणैः प्रापितस्यापि ग्रहणं कर्तव्यम्। तेन शत्रुसानजादीनाम् इत्संज्ञा स्यात्। इतः पूर्वम् अस्माभिः दोषः प्रदर्शितः यत् शत्रुसानचादीनाम् इत्संज्ञा न प्राप्नोति। आद्योच्चारणत्वभावात् अक्तप्रत्ययस्य
कवतु प्रत्ययस्य च अवयवानाम् इत्संज्ञा न प्राप्नोति उपदेशत्वभावातिति यदि उपदेशे अजनुनासिक इति सूत्रे उपदेशपदेन उद्देश्यस्यापि ग्रहणं स्यात् तर्हि अत्रापि संज्ञा स्यात्। तो ही गुणे ही प्रापितस्य तवतु इत्यादि प्रत्ययस्य संज्ञा स्यात्। लोक व्यवहारेणापि उद्देश्य उपदेशयोः संकीर्णत्वं दृश्यते। यथा यदि कश्चन मार्ग विषयकं प्रश्नं करोति उदिष्ट मे अनुवाक् इति अमुस्मिन् अवकाशे हस्त दक्षिणो ग्राह्यः इति एवं आदि गुणैः उत्तरिते उपदिष्ट मे पंथा इति व्यवहारो दृश्यते। ततः वार्तिककारस्य मते उपदेश शब्दार्थः उपस्थाप्यते। उपदेशपदे उद्देश्य उपदेशयोः उभयोः संग्रहे अभ्र आ अपः इत्यत्रापि इत्संज्ञा प्राप्नोति। शत्रु सानजादीनां क्यवादीनां यथा इत्संज्ञा स्यात् अभ्र आ अपः इत्यत्र इत्संज्ञायाः व्यावृतिः स्यात् तदर्थं कश्चन यत्नः करणीयः। अतएव एतदर्थं वार्तिककारेण कत्यायनेन उपदेशे अजनुनासिक इति सूत्रस्य स्थाने उपदेशने अजनुनासिक इति सूत्रं कर्तव्यम् इति उक्तम्। अर्थात् उपदेशे इत्यस्य स्थाने उपदेशने इति वक्तव्यम्। वार्तिककारस्य मते उपदिश्यते अनेन इति व्युत्पत्त्या करणे अर्थे ल्युट् प्रत्यये उपदेशनम् इति पदं निष्पन्नम्। उपदेशनम् इत्यस्य अर्थो भवति शास्त्रम्। अतः शास्त्ररूपः अर्थः कात्यायनेन अंगीकृतः। ततः भाष्यकारस्य मते उपदेश शब्दार्थः विविच्यते। उपदिश्यते अनेन इति व्युत्पत्त्या करणे अर्थे बाहुलकात् घञ् प्रत्यये उपदेश शब्दः निष्पद्यते। उपदेश शब्दस्य अर्थो भवति शास्त्रम्। वार्तिककार भाष्यकारयोः लक्ष्यं तु एकमेव। वार्तिककारस्य मते शास्त्ररूपः अर्थः, भाष्यकारस्य मतेपि शास्त्ररूपः अर्थः। अतएव लक्ष्यमेकं मार्गस्तु भिन्नः। उभाभ्यां शास्त्ररूपः अर्थः स्वीकृतः। उभयोः मते उपदिश्यते अनेन इति एका एव व्युत्पत्तिः। करणे अर्थे ल्युट् प्रत्ययो विहितः वार्तिककृतः, परन्तु करणे अर्थे घञ् प्रत्ययः कृतः भाष्यकृतः। करणे अर्थे घञ् प्रत्ययस्य विधानाय किमपि पाणिनिसूत्रं न वर्तते। अतः ल्युट् प्रत्ययः कृतः कात्यायनेन। एवं च उपदेशपदस्य स्थाने उपदेशनम् इति न्यासः कृतः। परन्तु बाहुलकात् घञ् प्रत्यये कर्णघयन्तेन उपदेश शब्देन शास्त्ररूपम् अर्थं विधाय वार्तिकं प्रत्याख्यातं भाष्यकृता। ततः नागेशमते उपदेश शब्दार्थः आलोच्यते। नागेशः भाष्यकारस्य मतम् अनुसरति। तस्य मते कर्णघयन्तः उपदेश शब्दः तस्यापि शास्त्रम् अर्थः। शास्त्रपदेन केषां ग्रहणम् इति जिज्ञासायां नागेशेन भाष्यवचनम् उद्धृतम्। तथा हि
शास्त्रपदेन प्रयोग शासन करणभूता धातु प्रातिपदिक प्रत्यय निपात आगम आदेश हलन्त्यम सूत्रे व्यवसित पदार्थत्वेन भाष्ये उक्ता गृह्यन्ते। शास्त्रपदेन प्रयोगाणाम यैहि शासनं भवति तेषां व्यवसितानाम् अन्त्यं गृह्यते। ते च प्रयोगाणां साध्वनुशासने करणभूताः भवन्ति न तु परिनिष्ठिताः। ते च धातु प्रातिपदिक प्रत्यय निपात आगमादेशाः व्यवसित पदेन भाष्ये उक्ता। नागेश मते तत्र एतेषां व्यवसितानाम् उदाहरणं दीयते। धातोः उदाहरणं डुक्रुञ्, प्रातिपदिकस्य उदाहरणं नदट्, प्रत्ययस्य उदाहरणम् अण्, निपातस्य उदाहरणम् आङ्, आगमस्य उदाहरणं धूट्, आदेशस्य उदाहरणम् इस् इति। अतः अभ्रो आ अपः इत्यत्र इस् संज्ञा न भवति। तस्य आ इत्यस्य परिनिष्ठितत्वात् साधुत्व अन्वाख्याने न करणभूतत्वम् अपितु परिनिष्ठितत्वम् एव। भावघयन्त उपदेश शब्दस्य हलन्त्यं सूत्रे अनुवृत्तौ दोषः आपतति। अधुना दोषः प्रदर्श्यते। उपदेशे अजनुनासिक इति सूत्रात् हलन्त्यं सूत्रं प्रति उपदेशपदम् अनुवर्तते। यदि पूर्वसूत्रे उपदेशपदं भावघयन्तं स्यात् अत्रापि हलन्त्यं सूत्रे अनुवर्तमानम् उपदेशपदं भावघयन्तं स्यात्। भावघयन्तपदस्य अनुवृत्तौ भवतः ठक्ससौ इति सूत्रेण विहितस्य ठक् प्रत्ययस्य अवयवभूतस्य ककारस्य इत्संज्ञा न स्यात्। यतो हि परवर्णस्य दकारस्य सत्वात् ककारस्य अन्त्यत्वं नास्ति। पाणिनिना एकं सूत्रं प्रणीतं भवतः ठक्ससौ। अनेन सूत्रेण प्रत्यय द्वयं विहितं। ठक् इति एकः प्रत्ययः, सस् इति अपरः प्रत्ययः। तत्र ठक् प्रत्ययस्य ककारस्य संज्ञा भवति, सस् प्रत्ययस्य सकारस्य संज्ञा भवति। किन्तु भवतः ठक्ससौ इति सूत्रस्य उच्चारणवेलायां ककारस्य अन्त्यत्वं नास्ति। यदि अन्त्यत्वं नास्ति तर्हि हलन्त्यम् इत्यनेन सूत्रेण ककारस्य इस् संज्ञा न स्यात् इति एकः दोषः। उपदेशे अन्त्यम् इत्यर्थे किं निरूपितम् अन्त्यत्वं विवक्षितम् इति मनसि जिज्ञासा उदेति। तत्र उपदिश्यमान समुदाय निरूपितम् अन्त्यत्वं स्वीकरणीयम्, तथा च उपदिश्यमान समुदायः ठक् सस् इति। तस्य अन्त्यः न ककारः। एवं च अन्त्यत्वाभावात् ककारस्य इस्संज्ञापत्तिरूपः दोषः अत्र प्रसज्यते इति नागेशेन प्रतिपादितम्। अपरः अपि दोषः आगच्छति। यदि उपदेशे
प्रत्ययत्वादि विशिष्टस्य समुदायस्य अन्त्यस्य इत्संज्ञा भवति इति स्वीक्रियते तदा प्रत्ययत्व विशिष्टः ठक् भवति तस्य अन्त्यस्य ककारस्य इत्संज्ञा सिद्ध। अत्र दोषः नास्ति इति शंका उदेति। वस्तुतः तादृशार्थ स्वीकारे हलन्त्यं सूत्रे उपदेश पदस्य अनुवृत्तिः व्यर्था स्यात् फलाभावात्। सूत्रे अन्त्यग्रहण सामर्थ्यात् एव यत्किंचित् समुदाय अन्त्यत्वस्य निराशो भवेत् तेन प्रत्ययत्वादि विशिष्टस्य अन्त्यस्य स्वतः लाभात् तदर्थम उपदेश पदस्य अनुवर्तनम व्यर्थम स्यात्। सूत्रे उपदेश पदस्य अनुवृत्तिः न भवति इति नागेशस्य मतम्। अधुना एतद् विविच्यते। हलन्त्यं सूत्रे उपदेश पद अनुवृत्तिः प्रयोजनरहिता। अतएव उपदेशे अजनुनासिक इति सूत्रे उपदेश ग्रहणस्य किं फलम् इति प्रश्ने अनुबन्धाः अनेकान्ताः इति अस्थितपक्षे, अस्थितपक्षे नाम असिद्धान्तपक्षे अफ्रो आ अटितः इति प्रयोजनम् उक्तं भाष्ये। अर्थात अटितः इत्यत्र ईट निषेध अभाव रूपम फलम प्रदर्शितम्, किंतु हलन्त्यं सूत्रे अनुवृत्त्यर्थम उत्तरार्थम इति नोक्तम्। असिद्धांत पक्षे प्रयोजन प्रतिपादन अपेक्षया उत्तरार्थम इति वक्तुम् उचितं स्यात्। अनेन भाष्येण प्रतीयते यत् उत्तरार्थम उपदेश पदम नावश्यकम्। उत अतः हलन्त्यं सूत्रे उपदेश पदस्य अनुवर्तनस्य किमपि फलं नास्ति इति नागेशेन प्रतिपादितम्। करणघयन्तः उपदेश शब्दः इति असमीचीनः इति शंका। अधुना विचारः करिष्यते। करणघयन्तः उपदेश शब्दः इति यत् भाष्यकारैः उक्तं नागेशेनापि समर्थितं तत्तु न समीचीनम् इति शंका आयाति। व्यवसित अन्त्यम् इति वक्तव्यम्। के पुनः व्यवसिताः धातु प्रातिपदिक प्रत्यय निपात आगम आदेशाः इति हलन्त्यं सूत्रे वार्तिकं वर्तते। भावघयन्त पक्षे आद्योच्चारणं विद्यमानम् अन्त्यमित्यर्थः उपपद्यते। तथा च उच्चारणन्त्यम् इति आश्रयितुं न शक्यते। अतः यत्किंचित् समुदायस्य ग्रहणे प्राप्ते तद् वारणाय व्यवसित अन्त्यम् इति वार्तिकं युज्यते। व्यवसितत्वं धातुत्वादिना धर्मेण परिच्छिन्नत्वम् अर्थात विशिष्टत्वम् इति अर्थः। परंतु करणघयन्त पक्षे उपदेश पदेन प्रयोग शासन करणभूतानां धातु प्रत्ययादीनां ग्रहणं भवति। एतादृशम् उपदेश पदं यदि
हलन्त्यं सूत्रं प्रति अनुवर्तते तदा धात्वादि निरूपित अन्त्यत्वस्य एव ग्रहणेन यत्किंचित् समुदायस्य अन्त्यस्य संज्ञा व्यावर्तते तेन व्यवसितान्त्यम् इति वार्तिकस्य कापि आवश्यकता नास्ति। अतः वार्तिकस्य अनारम्भः स्यात् इति शङ्का। अस्याः शङ्कायाः समाधानं क्रियते। वस्तुतः समुदायस्य उपदेशे अवयवानाम् उपदेशो जायते। उपदेशकरणं धातु अवयवेषु अपि वर्तते। अतः तेषाम् अवयवानामपि इत्वापत्तिवारणाय वार्तिकं सफलम् अस्ति। कृते च वार्तिके विवसितत्वपर्याप्त्यधिकरण समुदाय अन्त्यम एव गृह्यते। अतः न कोऽपि दोषः। भाष्यकारेण सूत्रे अन्त्यग्रहण सामर्थ्यात् समुदाय अन्त्यग्रहणं स्वीकृत्य वार्तिकं प्रत्याख्यातम्। अधुना अनुबंधरहितानां धातुत्वे दोषः प्रदर्श्यते। न धातुलोपार्धधातुके सूत्रे भाष्ये लुयादिशानुबंधकानां धातूनां स्थले अनुबंधलोपे कृते ततः धातु संज्ञा इति उक्तम्। अतएव अनुबंधरहितानाम् एव धातुत्वं स्वीकृतम्। व्यवसितस्य अन्त्यस्य ग्रहणे तु लुयादि धातूनाम् आद्यानुबंधानाम् इत्संज्ञा नोपपद्यते। यतः धातु संज्ञां विना इत्संज्ञायाः प्रवृत्तिः न संभवति। एवं च इत्संज्ञायाः अनन्तरं धातु संज्ञा कर्तुं न शक्यते इति शङ्का। अस्याः समाधानं क्रियते। वस्तुतः व्यवसित पदार्थ स्वीकारे धातुत्वादि योग्य घटितत्वम् इत्यर्थः विवक्षितः। लुय इत्यस्य सानुबंधकस्य धातु संज्ञा अभावेपि धातु यज्ञो लु शब्देन घटितत्वात् धातुपदेन ग्रहणं भवति। अतः अनुबंधलोपोत्तरं धातु संज्ञायामपि न दोषः। धातुत्वादि योग्य घटितत्वात् धातुत्वादि बोधकत्वात् इत्यर्थः। लुयोः लु धातु बोधकत्वम् अस्त्येव। अतः न कोऽपि दोषः। अधुना निपातस्य प्रातिपदिकार्थत्वे पृथक् निपातग्रहणं किमर्थम् इति शङ्का प्रदर्श्यते। अर्थवत् सूत्रे अर्थवत् निपातानां प्रातिपदिक संज्ञा स्वीकृता। कृत्तधित सूत्रे अनर्थकानां निपातानामपि प्रातिपदिक संज्ञा प्रतिपादिता। अतः निपातानां प्रातिपदिक ग्रहणात् व्यवसितन्त्यपदेन पृथक् रूपेण निपातोच्चारणं किमर्थम् इति शङ्का। अत्र व्यवसित अन्त्यपदेन प्रातिपदिक प्रत्यय निपात
आगम आदेश एतेषां ग्रहणं कृतं। तत्र प्रातिपदिकपदस्य उच्चारणं कृतम् एवं च निपातस्यापि ग्रहणं कृतं। यदि प्रातिपदिकपदेन निपातस्य ग्रहणं भवति तर्हि पुनरपि निपातग्रहणं किमर्थम् इति शङ्का याति। यतोपि निपातोपि प्रातिपदिकं भवति। यद्यपि द्योतकानामपि निपातानां शक्ति लक्षणा अन्यतर ज्ञान उपस्थित्य अर्थवत्वाभावेन अर्थवत् सूत्रेण प्रातिपदिक संज्ञा न भवति, तथापि कृत्तधित सूत्रेण निपातानां प्रातिपदिक संज्ञा सिद्ध्यति एव उपपद्यते एव इति शंका। अधुना समाधानं क्रियते। वस्तुतः निपात ग्रहणाभावे न कश्चन दोषः। प्रपंचार्थमेव निपात पदस्य उपादानं कृतं। ब्राह्मण वसिष्ठ न्यायेन निपात पदस्य पृथक् ग्रहणम् इति नागेशस्य मतम्। ब्राह्मण वसिष्ठ न्यायस्य अयमेव अभिप्रायो यत् ब्राह्मणम् आनय इति उक्ते ब्राह्मणान्तर्गतत्वेन वसिष्ठं मानेतुं शक्यते। परन्तु यथा ब्राह्मणं वसिष्ठं च आनय इति उक्ते ब्राह्मणपदात् पृथक् वसिष्ठपदम् उच्चारितं, तथैव अत्रापि प्रातिपदिकार्थ अन्तर्गतत्वेन निपातस्य बोधो भवति। तथापि निपातपदस्य पृथक् उपादानं कृतम्। उच्चारणार्थकस्य उपदेशपदस्य अनुवृत्ति अभावः प्रदर्शितः नागेशेन। अधुना विविच्यते तत्। करणघयन्तस्य उपदेशस्य ग्रहणे उदस्विति प्रातिपदिकत्वात् तस्य अन्त्यस्य तकारस्य इत्संज्ञा प्राप्नोति। अतः इत्संज्ञावारणाय प्रातिपदिकानां प्रतिषेधः अकृत्तधितान्तानाम् इति वार्तिकं पठितम्। उदस्वित् इति अव्युत्पन्नं प्रातिपदिकम् इति कयटो वदति। एवं च कृदन्त तधितान्तत्वयोः अभावात् अकृत्तधितान्तत्वेन प्रातिपदिकत्वेन इत्संज्ञा निषिध्यते। यदि उदकेन स्वयति वर्धते इति व्युत्पत्त्या सुई धातोः कोई प्रत्यये उदस्वित् शब्दः निष्पन्नः तदापि इत्संज्ञा न भवति। उदस्वित् तक्रम् इति अर्थः। न श्रवणं यस्य तत् अश्रवणम्, अश्रवणं च कृत्तधितम् इति अकृत्तधितम्। तदन्तानां प्रातिपदिकानाम् अन्त्यस्य न इत्संज्ञा इति वार्तिकार्थः स्वीकरणीयः। तेन कोई प्रत्ययस्य लोपेन अश्रूयमाण कृदन्तत्वात् प्रातिपदिकत्वात् च इत्संज्ञायाः प्रतिषेधः। एवं च कुंभकारः इत्यत्र अकारस्य श्रूयमाणत्वात् णकारस्य इत्संज्ञा भवति। कुंभं करोति इति विग्रहे कुंभ उपपदात् कृ धातुः अण् प्रत्ययः भवति। अत्र अण् प्रत्ययस्य णकारस्य इत्संज्ञा भवति, किन्तु अकारः श्रूयते। किन्तु उदस्वित् इत्यत्र यः कुय् प्रत्ययः, कुय् प्रत्ययस्य सर्वपहारः भवति, न किमपि अवशिष्यते। अतः तत्र अश्रूयमाणं भवति।
प्रयोजनाभावात् वार्तिकमिदं भाष्यकृता प्रत्याख्यातम्। यदि हलन्त्यमित्यत्र भावघयन्त उपदेश पदस्य अनुवृत्तिः स्यात् तदा उपदेशाभावात् प्रातिपदिकानाम् इत्वप्राप्तिरेव नास्ति। तदर्थं प्रातिपदिकानाम् इति वार्तिकस्य आरम्भः विफलः स्यात्। द्वयोः भाष्ययोः विरोध परिहारः क्रियते। आदेशः इति सूत्रे भाष्ये उदेशश्च प्रातिपदिकानां नोपदेशः इति उक्तम्। पस्पसन्निकस्य अन्ते अग्रहण प्रातिपदिकानाम् उपदेशः कर्तव्यः इति उक्तम्। अनयोः भाष्ययोः परस्परं विरोधो भवति, यतः प्रातिपदिकानामपि उपदेशः कर्तव्यः इति स्वीक्रियते। वस्तुतः अत्र द्वयोः भाष्ययोः न कोऽपि विरोधः। वस्तुतः अग्रहण प्रातिपदिकानां गणादौ अपठितानाम् उपदेशः कर्तव्यः इति भाष्ये उपदेश शब्दः ग्रहणार्थकः न तो आद्य उच्चारणार्थकः। प्रक्रिया सिद्ध प्रातिपदिकस्य ज्ञानम् अनुवाद रूपं भवति। तस्य प्रयोजनं संदेह निवृत्तिः। अतः द्वयोः भाष्ययोः न कश्चन विरोधः। उपदेशपद अननुवृत्तौ भाष्य विरोधः स्यात् इति पुनरपि शंका उत्थापिता। आद्योच्चारणार्थकस्य भावसाधनस्य उपदेशपदस्य अननुवृत्तौ तस्मिन्नीति निर्दिष्टे पूर्वस्य इति भाष्यवचनं विरुध्येत। तत्र हि भाष्ये उपदेशे इति उच्यमाना इत्संज्ञा न प्रकल्पेत इति उक्तम्। तस्मिन्नीति सूत्रे तस्मादित्युत्तरस्य इति सूत्रे च षष्ठी प्रक्लुप्तिः स्वीकृता भाष्यकृता। अर्थात सप्तम्यन्तार्थकमन्वयर्थकं पदं षष्ट्यन्तं भवति। एवं च पंचम्यन्तार्थ अन्वयर्थकं पदं षष्ट्यन्तं बोध्यम् इति भाष्ये प्रदर्शितम्। एवं च अत्र षष्ठी प्रकल्पकत्वपक्षे गुप्तिज्कितिभ्यः सनित्यत्र पंचम्यन्तार्थन्वयिनः सनपदस्य षष्ट्यन्तं स्यात्। अतः आदेश अनन्तरस्य अनिर्देशात् तस्य सनस्थाने स एव सनादेशः स्यात्। ततः परं सनस्थाने सनादेशे उपदेशाभावात् इत्संज्ञा न प्राप्नोति इति भाष्ये दोषः प्रदर्शितः। अस्य अयम् आशयो यत् यः आद्योच्चारितः सन् स तु स्थानी संजातः, जस्तु आदेश रूपः सन् स तु कल्पितः। तत्र तु पाणिनि उच्चारितः उपदेशो नास्ति। यदि अत्र आद्योच्चारणार्थकम् उपदेशपदं नानुवर्तेत तर्हि उपदेशस्य अभावेन इत्संज्ञायाः वारणस्य असंगत्या भाष्य विरोधः स्यात् इति शंका उदेति। अस्याः शंकायाः समाधानं क्रियते। वस्तुतः
अस्य भाष्यस्य एकदेशिनः उक्तित्वात् न ग्रहणीया यमुक्तिः। यमः ह्रस्वात् च वमुन् नित्यम् इति सूत्रे वमः इति पंचम्यन्तं पदम् अचीति सप्तम्यन्तं पदम्। अत्र पंचमी सप्तम्योः उभयोः निर्देशात् तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इति सूत्रद्वयस्य प्राप्तिर्भवति। अतः पूर्वस्य मूढागमः स्यात् परस्य न इति भाष्ये शंका उत्थापिता। एवं च परत्व अनवकाशत्वाभ्यां पंचमी निर्देशो बलवान इति सिद्धांतिना उक्तम। अर्थात पंचमी भवति परा अनवकाशाच। अतः उभयो निर्देशे पंचमी सप्तम्योः निर्देशे पंचमी निर्देशो बलवान इति परिभाषया सिद्धांतिना भाष्यकृता समाहितम्। अस्य भाष्यस्य एकदेशी उक्तित्वं साध्यते। अधुना पूर्वोक्त समाधानानन्तरं यथार्थं वा षष्ठी निर्देशः कर्तव्यः इति अन्यत् समाधानम् उपन्यस्तम्। अर्थात सूत्रे एव षष्ठी निर्देष्टव्या। यथा वमः ह्रस्वात् अचि वमुन् नित्यम् इत्यत्र अचि इत्यस्य स्थाने अचः इति षष्ट्यन्तं पठितव्यम् इति आशय। एवं च सप्तमी निर्देशस्य अभावात् तस्मिन्निति परिभाषायाः प्राप्तिरेव नास्ति। अतः न दोषः। वस्तुतः गौरवग्रस्तत्वात् समाधानम् इदं न समीचीनं प्रतिभाति। यतः इतोऽत् सर्वनाम स्थाने इति सूत्रात् सर्वनाम स्थाने इति पदं गोतोणीति इति सूत्रं प्रति अनुवर्तते। एवं च वमः ह्रस्वादचि इति सूत्रे अचि इति सप्तमी निर्देशस्य ऊञ्च पदे इत्यत्र आवश्यकता अस्ति। अतः षष्ठी सप्तमी इति उभयो निर्देशे गौरवं स्यात्। अतः एषा एकदेशिनः उक्तिः। अन्या एकदेशी उक्तिः उपस्थाप्यते। अन्येन एकदेशिना उक्तं षष्ठी प्रकल्पकत्वपक्षेपि दोषो नास्ति। कृते आदेशे यदि संज्ञा प्रवर्तेत तदा उपदेश अभावात् इस संज्ञायाः प्रवृत्तिः न संभाव्यते। परंतु इस संज्ञा लोपाभ्याम अनंतरम आदेशो विधीयते। अतः न दोषः। उपदेश कालोत्तरमेव इस संज्ञायाः विधानं भवति। उपदेशाभावात् न इत्संज्ञा इति उक्तिः व्याहता। एतत् सर्वम् एकदेशी मतम्। भाष्ये समाधानान्तरं प्रदर्शितम् तज्जथा अथवा नानुत्पन्ने शनि प्रक्लुप्त्या भवितव्यम् इति उक्तम्। यदा च उत्पन्नः सन् तदा कृतसामर्थ्या पंचमीति प्रक्लुप्तिः न भविष्यति इति समाधानान्तरं भाष्ये उक्तम्। अन्यापि एका एकदेशी उक्तिः वर्तते। हलन्त्यं सूत्रे उपदेशपदं नानुवर्तते इति मत्वा इदं समाधानं प्रदत्तम्। सन् प्रत्यये कृते सति तस्य षष्ट्यन्तत्वं कल्प्यते न तु अनुत्पन्ने सनि। सनः उत्पत्ति अनन्तरम् अव्यवहिततरोत्व विशिष्टस्य सनः उत्पादने पंचमी सफला जाता। अतः षष्ठी प्रकल्पकत्वस्य आवश्यकता नास्ति। तस्मात् उपदेशपदस्य अभावे न दोषः। उपदेशे अजनुनासिकः इति
इति सूत्रस्य भाष्यम् एतद् सूत्रार्थस्य निर्णये प्रवृत्तम्। अतः अस्य भाष्यस्य अनुरोधेन उपदेशपदस्य हलन्त्यं सूत्रे अनुवृत्ति कल्पना असंगता स्यात्। एवं च आद्योच्चारणार्थत्वमपि तस्य न सिद्ध्यति इति सिद्धान्तः। अयूण सूत्राणाम् अन्त्यवर्णानाम् इत्संज्ञा साधन उपायः अधुना प्रदर्श्यते। हलन्त्यं सूत्रे व्यवसित अन्त्यग्रहणे धातु प्रातिपदिक निपात प्रत्यय आगम आदेशानाम् एव ग्रहणं भवति। एषु अयूण इत्यादीनां माहेश्वर सूत्राणाम् अंतर्भावो न भवति। अतः येषाम् अन्त्यानां णकारादीनां कथम् संज्ञा स्यात् इति शंका जागर्ते। वस्तुतः अयूण इत्यादीनामपि क्रमबोधकत्वेन अर्थवत्वात् प्रातिपदिकत्वम् इति नागेशेन उक्तम्। अर्थात् येषां क्रमवत् वर्णबोधकत्वेन अर्थवत्वम् अस्ति। अतः येषाम् अयूण इत्यादीनां प्रातिपदिकत्वं समागतम्। अतः णकारादिषु अनुबन्धेषु प्रातिपदिक निरूपित अन्त्यत्वस्य विद्यमानात् इस संज्ञा प्रवर्तते। एवं च चित्रं चुहुकु इत्यत्र चूकु इत्यस्यापि प्रातिपदिकत्वम् अस्ति। इत्थम् उपदेश शब्दार्थ विषये विचारः संजातः। अधुना अस्य पाठ्यस्य सारांशः उपस्थाप्यते। लिखितमते उपदेश शब्दः भावसाधन, उपदेशनम् उपदेशः इति। उपसर्गात् दिश धातुः भावे अर्थे घञ् प्रत्ययः तस्य आद्योच्चारणम् अर्थः। अज्ञात स्वस्वरूप ज्ञापकत्वम् आद्यत्वम्। आद्योच्चारणार्थकः उपदेश शब्दः कयटेन स्वीकृतः। भावघयन्त पक्षे शत्रुसानकवतु प्रत्ययानाम् अन्त्य अवयवानां न इत्संज्ञा। प्रत्यक्षम् आख्यानम् उपदेशः गुणैः प्रापणम् उद्देश्य। वार्तिककारस्य मते उपदेशपदस्य स्थाने उपदेशने इति वक्तव्यम्। उपपूर्वकात् दिश धातोः करणे अर्थे ल्युट् प्रत्यये उपदेशनम् इति पदं निष्पन्नम्। उपदिश्यते अनेन इति व्युत्पत्त्या उपदेशनम् इति। उपदेशनम् शास्त्रम्। भाष्यकारस्य मते उपपूर्वकात् दिश धातोः करणे अर्थे बाहुलकात् घञ् प्रत्यये उपदेश शब्दः निष्पन्नः। उपदिश्यते अनेन इति उपदेशः। उपदेशः नाम शास्त्रम्। नागेशेनापि कर्णघयन्तः उपदेश शब्दः स्वीकृतः। हलन्त्यं सूत्रे उपदेशपदस्य अनुवृत्तिः नावश्यकी इति नागेशस्य सिद्धान्तः। शास्त्रपदेन प्रयोगशासनकरणभूतानां धातु प्रातिपदिक प्रत्यय निपात आगम आदेशानां ग्रहणं भवति।